सर्वेभ्यो नमो नमः। भवतां श्रमेषाम् आदरणीयानाम् आचार्यचराणां गुरुजनवृन्दानां काव्यामृतमित्यस्मिन् आमुखपटले हार्दं स्वागतम् अभिनंदनं च वर्तते। आप सभी संस्कृतनिष्ठ सुधी श्रोताओं का काव्यामृतम इस आमुख पटल पर हार्दिक स्वागत एवं अभिनंदन है। मित्रों, आज हम लोग पुनः महर्षि व्यास प्रणीत श्रीमद् भागवत महापुराण के अंतर्गत द्वितीय स्कंध दशम अध्याय पारायण श्रृंखला में समुपस्थित हैं। इस अध्याय में पुराण लक्षणानि, पुराण के लक्षण, विराट पुरुष विग्रहे इंद्रिय तद अधिष्ठात्रिदेवानाम उत्पत्तिश्च, अर्थात पुराण के लक्षण क्या है, विराट पुरुष के पूरे संपूर्ण शरीर का विग्रह का वर्णन तथा नाना प्रकार की जो इंद्रियां हैं उन इंद्रियों की उत्पत्ति कैसे हुई, उनके अधिष्ठात्री देवता कौन है, इसका निरूपण इस अध्याय में किया गया है। आइए हम लोग पारायण श्रृंखला को प्रारंभ करते हैं। अथ दशमोऽध्यायः। ओम नमो भगवते वासुदेवाय। श्रीशुक उवाच अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः। दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ति महात्मानः श्रुतेनार्थेन चाञ्जसा। भूतमात्रेन्द्रियधियां जन्म सर्ग उदाहृतः ब्रह्मणो गुणवैषम्याद् विसर्गः पौरुषस्मृतः। स्थितिर्वैकुण्ठविजयः पोषणं तदनुग्रहः मन्वन्तराणि सद्धर्म ऊतयः कर्म वासनाः। अवतारानुचरितं हरेश्चास्यानुवर्तिनां सति सतामीश कथाः प्रोक्ता नानाख्यानोपबृंहिताः। निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिरहित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः। आभासश्च निरोधश्च यतश्चाध्यायवसीयते। आभासश्च निरोधश्च यतश्चाध्यावशीयते। स आश्रयः परं ब्रह्म परमात्मेति शब्द्यते। योऽध्यात्मिकोऽयं पुरुषः सोऽसावेवाधिदैविकः यस्तत्रो भयविच्छेदः पुरुषो ह्याधिभौतिकः। एकमेकतरा भावे यदा नोपलभामहे त्रितयं तत्र यो वेद सात्मा स्वाश्रयाश्रयः। पुरुषोऽण्डं विनिर्भिद्य यदासौ सा विनिर्गतः आत्मनो यनमन्वीक्षन् अपोस्राक्षि शुचिः। आत्मनो यनमन्वीक्षन् नपोस्राक्षि शुचिः। तास्वसासीत् स्वसृष्टासु सहस्र परिवत्सरान्। तेन नारायणो नामो यदापः पुरुषोद्भवाः। द्रव्यं कर्म च कालश्च स्वभावो जीव एव च। यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया। एको नानात्वमन्विच्छन् योगतल्पात् समुत्थितः। वीर्यं हिरण्मयं ते देवो मायया व्यसृजत् त्रिधा। अधिदैवमथाध्यात्म मधिभूतमिति प्रभुः। यथैकं पौरुषं वीर्यं त्रिधा विद्यते तच्छृणु। अन्तः शरीरव आकाशात् पुरुषस्य विचेष्टतः। ऊजः सौबलं यज्ञे ततः प्राणो महानशुः। अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु। अपानन्तमपानन्ति
नरदेवमिवानुगाः प्राणेन क्षिपताक्षुत्रिट् अन्तरा जायते प्रभोः पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यत मुखस्थालु निर्विन्नं जिह्वा तत्रोपजायते ततो नानारसो यज्ञे जिह्वयायोधिगम्यते विवक्षोर्मुखतो भूम्नो वह्निर्वाग्व्याहृतं तयोः जले वै तस्य शुचिरं निरोध समजायत नासिके निरभिद्येतां दोधूयति नभस्वति तत्र वायुर्गन्धवहो घ्राणो न जिघृक्षतः यदात्मनि निरालोकम् आत्मानं च दिदृक्षतः निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनस्तज्जिघृक्षतः कर्णौ च निरभिद्येतां दिशः श्रोत्रं गुणग्रहः वस्तुनो मृदुकाठिन्य लघुगुर्वोष्णशीततां जिघृक्षितस्त्वं निर्भिन्ना तस्यां रोममहीरुहाः तत्र चान्तर्बहिर्वातस्त्वचालब्धो गुणो वृतः हस्तौ रुरुहतुस्तस्य नानाकर्म चिकीर्षया तयोस्तु बलमिन्द्रश्च आदानमुभयाश्रयं गतिं जिगीषितः पादौ रुरुहातेऽभिकामिकां पदव्यां यज्ञस्वयं हव्यं कर्मभिक्रियते नृभिः निरभिद्यत शिष्णो वै प्रजानन्दामृतार्थिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् उत्सृशिक्षोर्धातुमलं निरभिद्यत वैगुदं ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः आशिश्रिप्सोः पुरः पुर्या नाभिद्वारम् अपानतः तत्रापानस्ततो मृत्युः पृथकत्वम् उभयाश्रयम् आदित्सोरन्नपानानाम् आसन् कुक्षन्त्यनाडयः नद्यः समुद्राश्च तयोः तुष्टिः पुष्टिः तदाश्रये निदिध्यासोरात्ममायां हृदयं निरभिद्यत ततो मनस्ततश्चन्द्रः संकल्पः काम एव च त्वक्चर्ममांसरुधिर मेदो मज्जास्थिधातवः भूम्यप्तेजो मया सप्त प्राणो व्योमाम्बुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणा मनः सर्वविकारात्मा बुद्धिर्विज्ञानसूपिणी एतद् भगवतो रूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्चावर्णैरष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं मां मनसः परम् अमूनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विपश्चितः न वाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नामरूप क्रिया धत्ते सकर्मा कर्मकः परः प्रजापतीन् मनून् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारण गन्धर्वान् विद्याध्रासुरगुह्यकान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषोरगान् मातृरक्षः पिशाचांश्च भूत प्रेत भूत विनायकान् कूष्माण्डोन्माददेव बेतालान् यातुधानान् गृहानपि खगान् मृगान् पशून् वृक्षान् गिरीन्द्रपसरीसृपान् दुविधाश्चतुर्विधा येने जलस्थान नभौकशः कुशला कुशला मिश्राः कर्मणां गतयस्त्विमाः सत्त्वं रजस्तम इति तिस्रः सुरनिर्नारकाः तत्राप्येकैकसो राजन् विद्यन्ते गतयस्त्रिधा यदेकैकतरोऽन्याभ्यां स्वभाव उपहन्यते
स एवेदं जगद्धाता भगवान् धर्मरूपधृक् पुष्णाति स्थापयन् विश्वं तिर्यं नरसुरात्मभिः ततः कालाग्निरुद्रात्मा यत्सृष्टमिदमात्मनः सन्नियक्षति कालेन घनानीकमिवानिलः नित्यं भावेन कथितो भगवान् भगवत्तमः नित्यं भावेन हि परं दृष्टुमर्हन्ति सूरयः नास्य कर्मणि जन्मादौ परस्यानुविधीयते कर्तृत्वप्रतिषेधार्थं माययारोपितं हि तत् अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः विधि साधारणो यत्र सर्गाः प्राकृत वैकृताः परिमाणं च कालस्य कल्पलक्षण विग्रहं यथा पुरस्ताद् व्याख्यास्ये पाद्म्यं कल्पमथो शृणु शौनक उवाच यदाहनो भवान् श्रुतच्छत्ता भागवतोत्तमः चचार तीर्थानि भुवस्त्यक्त्वा बन्धून् सुदुस्त्यजान् कुत्र कौशारवेयस्तस्य संवादोऽध्यात्मसंस्थितः यद्वासा भगवांस्तस्मै पृष्टस्तत्त्वमुवाचः ब्रूहि नस्तदिदं सौम्य विदुरस्य विचेष्टितम् बन्धुत्यागनिमित्तं च तथैवागतवान् पुनः श्रुत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन् महामुनिः तद्वो विदास्ते शृणुत राज्ञः प्रश्नानुसारतः इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानुवर्णनं नाम 10 हरिः ओम तत्सत। यहीं पर मित्रों द्वितीय स्कंध विश्रमित होता है। कल से हम लोग तृतीय स्कंध पारायण करना प्रारंभ करेंगे। पुनः आप सभी लोगों का हार्दिक स्वागत अभिनंदन वंदन करते हुए वाणी को विराम। नमो नमः। धन्यवाद।